श्रीपादुकासहस्रं पद्मरागपद्धतिः श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। प्रपद्ये रङ्गनाथस्य पादुकां पद्मरागिणीं पदैकनियतां तस्य पद्मवासामिवापराम् अतिवाङ्मनसं विचिन्त्य शौरेः पदरक्षे पदपद्मसौकुमार्यं परिपुष्यसि पद्मरागभासा पदवीमाहित पल्लवामिव त्वं पदपल्लवसङ्गिभिः प्रदीप्तैः अधिकोल्लासिभिः अम्बपद्मरागैः अनलेशयनं क्वचिन्मुरारेः अविसंवादयसीव पादुके त्वं विवृणोति रङ्गपतिरत्नपादुके त्वयि पद्मराग मणिपद्धतिः शुभा निबिडोरुसङ्घटन पीडनक्षरत् मधुकैटप क्षतजपङ्कवासनां प्रतियन्ति रङ्गपतिपादुके जनाः तव पद्मराग मणिरश्मिसन्ततिम् अभिजग्मुषां त्वदनुभावकण्ठितात्
त्वदनुभावकण्टितात् अघसञ्चयाद्विगलिताम् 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 असृक्षठाम् असृक्षटाम् असृक्षटाम् पश्यन्ति रङ्गेश्वर पश्यन्ति रङ्गेश्वर पश्यन्ति रङ्गेश्वर पादुके त्वाम् पादुके त्वां पादुके त्वां पौराङ्गनाः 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 स्पर्शितरागबन्धाम् स्पर्शितरागबन्धां स्पर्शितरागबन्धां शृङ्गारयोनेः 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 ज्वलनस्य दीप्तैः ज्वलनस्य दीप्तैः ज्वलनस्य दीप्तैः अङ्गारजालैरिव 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 पद्मरागैः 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 अवैमि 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 दोषाभगमस्य हेतुम् दोषापगमस्य हेतुं दोषापगमस्य हेतुं तामोपहाम् तामोपहां तामोपहां सम्भृतपद्मरागाम् संभृतपद्मरागां संभृतपद्मरागाम् अशेषवन्द्याम् अशेषवन्द्याम् अशेषवन्द्यां मणिपादुके त्वाम् मणिपादुके त्वां मणिपादुके त्वां रङ्गेश सूर्योदय रङ्गेश सूर्योदय रङ्गेश सूर्योदय पूर्वसन्ध्याम् पूर्वसन्ध्यां पूर्वसन्ध्याम् अवाप्य पादावनी अवाप्यपादावनी अवाप्यपादावनी रङ्गभर्तुः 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 पादाम्बुजे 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 पल्लवसंस्तराभाम् पल्लवसंस्तराभां पल्लवसंस्तराभां त्वत्पद्मराह त्वत्पद्मराग त्वत्पद्मराग द्युतयो भजन्ते द्युतयो भजन्ते द्युतयो भजन्ते कालानलत्वम् कालानलत्वं कालानलत्वं कलुषाम्बुधेर्नः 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 निसर्गसिद्धम् निसर्गसिद्धं निसर्गसिद्धं मणिपादरक्षे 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 देवस्य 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 रङ्गावसतप्रियस्य रङ्गावसथप्रियस्य रङ्गावसथप्रियस्य बालार्कवर्णाः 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 पदपद्मरागम् पदपद्मरागं पदपद्मरागं त्वत्पद्मरागाः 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 पुनरुक्तयन्ती पुनरुक्तयन्ति पुनरुक्तयन्ति पदेन विश्वम् पदेन विश्वं पदेन विश्वं मणिपादरक्षे मणिपादरक्षे
मणिपादरक्षे पत्न्या समं पत्न्या समं पालयतो मुरारेः पालयतो मुरारेः यशः पयोधौ यशः पयोधौ परिकल्पयन्ती परिकल्पयन्ती प्रवाळशोभां तव पद्मरागाः तव पद्मरागाः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।